जैमिनेः एवं तस्य तद्वाक्यगणस्य जैमिनेः ब्रह्मनिष्ठत्वं तद्गुरुणा बादरायणेन जिज्ञास्यते स्वशास्त्रे तथा मन्मथ उपन्यासात् तद्भूतानाम् इति जैमिनिसूत्रार्थम् आह तस्मात् केषाञ्चित् एवं सोरोदीति यदरोदीति इत्यादि वाक्यानां न तु उपनिषदाम् अपि इत्यर्थः। तस्मात् तस्मात् कर्मप्रकरणस्थानां केषाञ्चित् वाक्यानां स्वार्थान् त्यक्त्वैव तत्परत्वं तेन समर्थितं न तु अन्यत्। तस्मात् कर्मप्रकरणस्थानां केषाञ्चित् वाक्यानाम् इत्यस्य अर्थः कः? सोरोदीति यदुरोदी तद्रुद्रस्य रुद्रत्वम् इति मीमांसायाम् इदं वाक्यं श्रूयते अस्माकं। सः अरोदीत् यस्मात् सः अरोदीत् तस्मात् तद्रुद्रस्य रुद्रत्वम् इति वर्तते। तस्य अर्थः कः? सोरोदीत् यत् अरोदीत् यस्मात् कारणात् अग्निः अरोदीत् तस्मात् कारणात् तद्रुद्रस्य रुद्रत्वम् अर्थात् रजतस्य रजतत्वम् इत्यर्थः। जैमिनी मते तत्र मीमांसायाम् एवम् उक्तं भवति तत्र। हरि ओम्। अत्र सर्वाण्यपि तत्र पुटानि न उपलभ्यन्ते। संस्कृतमात्रं वा? एवम्। अतः तत्र तत्र विस्तृतरूपेण तानि वाक्यानि तत्र लिखितानि सन्ति। सोरोदीति यदरोदि तद्रुद्रस्य रुद्रत्वं यदा देवाः पुनः सर्वम् अपि सम्पद्वस्तु एकत्र आनीय स्थापितवन्तः अग्निं प्रत्युक्तवन्तः, हे अग्ने एतत् सर्वं रक्षतु भवान् इति। परन्तु अग्निः तद्वस्तु गृहीत्वा धावितुं सः प्रवृत्तः। तदानीम् अग्निम् उद्दिश्य भर्त्सनं कृतवन्तः, ताडनादिकं कृतवन्तः इति वर्तते। तदानीम् अग्निः रुरोद, रोदनं चकार। तदानीम् अग्नेः नयनसकाशात् अश्रूणि पतितानि। तानि अश्रूणि एव अत्र रजतरूपेण परिणमितानि इति मीमांसायां कथा उच्यते। सोरोदीत् यदरोदीत् तद्रुद्धस्य रुद्रत्वम् इत्यस्मिन् वाक्ये इत्यादि वाक्यानां न तु उपनिषदामपि इत्यर्थः। एवञ्च केषाञ्चित् वाक्यानां सः अरोदीत् तस्मात् कारणात् रुद्रस्य रुद्रत्वम् इति यद्वाक्यं वर्तते तत्र पुनः कर्मपरत्वं तस्य समर्थितं वर्तते। एवञ्च कर्मप्रकरणस्थानां यतः कर्मप्रकरणस्थं तद्वाक्यम् अतः तत्र स्वार्थान् त्यक्त्वैव तत्परत्वं तेन समर्थितं न त्वन्यत्। अतः तत्र कर्मपरत्वं जैमिनिना समर्थितं। सर्वेषां वाक्यानाम् एवम् एव कर्मपरत्वं समर्थनीयम् इति जैमिनेरपि अभिप्रायः नास्ति। अतः न अन्यत्। अतः
उपनिषद्वाक्यानां तथा कर्मपरत्वम् अवश्यं वक्तव्यम् इति जैमिनेरपि अभिप्रायः न वर्तते। अतः कर्मपरत्वम् अवश्यम् अङ्गीकरणीयम् इति वादः न समीचीनः इति अत्र उच्यते। अपि च सोरोदीत् यदरोदीत् तद्रुद्रस्य रुद्रत्वम् इति वाक्यस्य अस्माभिः अन्यार्थः उच्यते। यतः ब्रह्मणा सृष्टः अयं रुद्रः, ब्रह्मपुत्रः अयं रुद्रः, तस्य सर्जनानन्तरं यदा स तु शिवः समुत्पन्नः, तस्य एकादशमूर्तयः आसन्। तदानीं सः साक्षात् मम स्थानानि कुत्र वर्तन्ते, मम अधिकारः कः इति रूपेण सः रोदनं चकार इति वर्तते। अतः शिवस्य यानि अश्रूणि पतितानि तानि रजतरूपेण परिणमितानि इति भागवते एवम् उच्यते। अतः सोरोदीत् यदरोदीत् तद्रुद्रस्य रुद्रत्वम् इति वर्तते। एवञ्च तत्र एवं कर्मपरत्वं जैमिनिना तत्र अङ्गीकृतं वर्तते। स्वार्थान् त्यक्त्वा उपनिषदां तथा मास्तु इति उच्यते। स्वार्थान् त्यक्त्वा इति वर्तते। विधिवाक्यैकवाक्यत्वेपि स्वार्थपरता न हीयते। विधिवाक्येन एकवाक्यत्वं वक्तुं शक्यते, तथापि स्वार्थपरत्वं तस्य वाक्यस्य योऽयमर्थः वर्तते, तस्य वाक्यस्य यत्र तात्पर्यं वर्तते तत् तात्पर्यं तु न हीयते इति उच्यते। तदेव उच्यते कर्म स्वार्थान् त्यक्त्वैव तत्परत्वं तेन समर्थितं न तु अन्यत्, तस्मात् ब्रह्मपरमेव एतत् इति स्फुटम्। अतः सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि वाक्यं वर्तते। सत्यं ज्ञानमनन्तं ब्रह्म इति यद् वाक्यं वर्तते, अत्र किमुच्यते? भगवतः ब्रह्मणः लक्षणम् उच्यते। सत्यत्वं ज्ञानत्वम् अनन्तत्वम् इति ब्रह्मणः लक्षणम्। एतत् त्रयमपि एतत् ब्रह्मणः लक्षणम् इत्युच्यते। अत्र पुनः उत्तरत्र तद् ब्रह्म जिज्ञासितव्यम् इति ब्रह्मविषयकजिज्ञासा करणीया इति कार्यमपि उत्तरत्र उच्यते। एवञ्च तत्रैव तात्पर्यम् इति नार्थः, किन्तु ब्रह्मलक्षणकथनेऽपि तात्पर्यं वर्तते अस्य वाक्यस्य। सिद्धार्थस्य ब्रह्मणः लक्षणमेव उच्यते अत्र। सत्यत्वं ब्रह्मणि वर्तते, ज्ञानत्वम् अनन्तत्वं वर्तते इत्येव कथनेऽपि अस्य वाक्यस्य तात्पर्यं वर्तते। न केवलम् उत्तरत्र यदि तद्विजिज्ञासस्व तद्ब्रह्मेति इति वर्तते उत्तरत्र। अतः तदर्थम् अत्र एवं ब्रह्मणः लक्षणमुक्तम् इति न। अतः स्वार्थं विहाय अन्यपरत्वं सर्वत्रापि उपनिषद्वाक्यानां वक्तुं न शक्यते। अतः स्वार्थान् त्यक्त्वैव तत्परत्वं तेन समर्थितं न तु अन्यत्, तस्मात् ब्रह्मपरमेव एतत् इति स्फुटम्। अतः सत्यं ज्ञानमनन्तं ब्रह्म इत्यादि वाक्यानां ब्रह्मपरत्वं सिद्धम् इति अस्माभिः उच्यते। अनेन किं ज्ञातं भवति इति चेत्, जैमिनिमतम् अस्माभिः वेदान्तिभिः अस्माभिः जैमिनिमतं नानुश्रियते। जैमिनिमते पुनः सर्वेषां वाक्यानां कार्यपरत्वम् अथवा कार्यपरं यद्वाक्यं वर्तते तेन सह तदङ्गत्वम् अन्येषां वाक्यानाम् इति यदुच्यते तत् अस्माभिर्नाङ्गीक्रियते। सिद्धे व्युत्पत्तिः वर्तते वाक्यानाम् इति यदि ब्रूमः तर्हि
प्रवृत्तिः अथवा निवृत्तिः न भवति इति न वक्तव्यम्। यदि कार्यपरत्वम् उच्यते तर्ह्येव प्रवृत्तिः, अन्यथा न प्रवृत्तिः इति नियमः न समीचीनः इति वेदान्तिनाम् अभिप्रायः वर्तते। एतावदुक्तम्। ओम् ईक्षते नाशब्दम् ओम् इति उत्तरत्र सूत्रं भवति। तत्र पुनः तस्य पुनः समन्वयाधिकरणं स्वार्थपरता नहीयते। तेन जैमिनिना अन्यार्थोत्पत्तिकस्तु शब्दस्य अर्थेन सम्बन्धः इति तदुक्ति विरोधः स्यात् इति भावः। अपि च जैमिनिः यदि एवं वदति अन्यार्थोत्पत्तिकस्तु शब्दस्य अर्थेन सम्बन्धः इति यः उक्तिः तस्यैव उक्तिर्वर्तते, तया उक्त्या तस्य विरोधोऽपि भवति, अतः तन्नाङ्गीक्रियते इति अस्माभिः उच्यते। अन्यत्र अन्यत्र सर्वं वर्तते भोः। हरे नमः। 1485 85 मध्ये यद्वर्तते तदत्र नोपलभ्यते स्यात् इति भावः। इदानीं पुनः उत्तरत्र समन्वयाधिकरणम् अवतरणिकाभाष्य इति वर्तते किल। अवतरणिकाभाष्यं तदेव वा पुनः तत्र किमपि वर्तते वा मध्ये? न वर्तते किल। 95 पेज् आगतम् इदानीम्। अतः अवतरणिकाभाष्यम् अतः पूर्वार्थधारढ्याय ब्रह्मणः सर्ववेदवेद्यत्वम् उच्यते। योऽसौ सर्वैर्वेदैर्गीयत इति गोपालोपनिषदादिः सर्वे वेदाः यत्पदम् आमनन्ति इति कटवल्याञ्च पठ्यते। तत्र संशयः सर्ववेदवेद्यत्वं विष्णोः अयुक्तं न वा इति। वेदेषु प्रायेण कर्मविधानदर्शनात् अयुक्तं तस्य तत् वृष्टिपुत्रस्वर्गादिफलकानि कारीरि पुत्रकाम्येष्टि ज्योतिष्टोमादीनि कर्माणि साङ्गानि सेति कर्तव्यानि विदधतः वेदाः दृश्यन्ते। ते च प्रमाणत्वेन स्वविषय अवगतिपर्यवसायिनः विष्णुपरतया न शक्याः नेतुम् इति प्राप्ते। समन्वयाधिकरणम् इति वर्तते। अस्मिन् अधिकरणे किं क्रियते? इदानीं पूर्वं यदुक्तम् अस्माभिः, अर्थात् जगज्जन्मादिकारणत्वं ब्रह्मणः लक्षणम् इति उक्तम्। जगज्जन्मादि अनन्तरं शास्त्रयोनित्वात् इति सूत्रेण भगवतः विष्णोः शास्त्रैकसमधिगम्यत्वम् अस्माभिरुक्तम्। शास्त्रैकसमधिगम्यत्वं नाम किम्? सकलवेदैः भगवानेव उच्यते इति शास्त्रप्रतिपाद्यत्वं तत्र उच्यते इति अस्माभिरुक्तम्। कानि तानि शास्त्राणि इति विचारे पुनः उपनिषदादीनि सर्वे वेदाः यत्पदम् आमनन्ति इति वर्तते। अतः वेदेषु कश्चन भागस्यैव भगवत्परत्वम् इति नाङ्गीक्रियते अस्माभिरपि। सर्वोऽपि वेदभागः भगवत्परः भवितुमर्हति। एवञ्च तदेव उच्यते तत्र सर्ववेदवेद्यत्वं भगवतः ब्रह्मणः उच्यते। परम् एतद्वाक्यं कुतः उच्यते चेत्
सर्वाण्यपि वाक्यानि भगवत्पराणि इति न कथयन्ति। ऐक्यपराणि कानिचिद् वाक्यानि वर्तन्ते, तान्येव वाक्यानि भगवत्पराणि भवन्ति। अन्यानि वाक्यानि तत्पोषकत्वेन तत्र उपस्थापितानि। अपि च सर्वाण्यपि वाक्यानि विषयप्रतिपादने, तत्र सिद्धान्तार्थप्रतिपादने प्रयुक्तानि अथवा लिखितानि अथवा कथितानि इति नोच्यन्ते तैः। उपनिषदि अपि कानिचिद् वाक्यानि वर्तन्ते, तानि वाक्यानि अनुवादकवाक्यानि। कानिचिद् वाक्यानि वर्तन्ते, तानि वाक्यानि पुनः सिद्धान्तप्रतिपादिकानि वाक्यानि इति तेषां मतं वर्तते। अतः तत् खण्डयितुम् अस्माभिरेवमुच्यते, तथा वेदे कश्चन विभागो नास्ति। तैः सर्वेषां वाक्यानां तत्र परमपुरुषार्थप्रतिपादकत्वं वा ब्रह्मप्रतिपादकत्वं वा नाङ्गीक्रियते। परन्तु अस्माभिरपि उपनिषदैकगम्यत्वम् इति उक्तम् अस्माभिः शास्त्रयोनित्वात् इत्यत्र। परन्तु उपनिषदि अथवा सर्वैः वेदैः सर्वैः वाक्यैः भगवान् उच्यते वा न वा, भगवतः प्रतिपादनं क्रियते वा न वा, अद्वैतिभिः यथा अङ्गीक्रियते तथा अङ्गीक्रियते वा इति चेत् न। अतः तादृश अर्थस्य धार्ढ्याय इदानीं ब्रह्मणः सर्ववेदवेद्यत्वम् उच्यते। सकलवेदैः अपि इदं ब्रह्म एव उच्यते। विष्णोः प्रतिपादने एव सर्वाण्यपि वाक्यानि तत्र प्रसृतानि। न केवलं वाक्यानि, एकैकं पदम् अक्षरं तत्सर्वमपि लौकिकवैदिकवेदभिन्न वर्णात्मकध्वन्यात्मक अशेषशब्दाः भगवत्पराः एव भवन्ति इति अस्माकं मतं। तदेव उक्तं योऽसौ सर्वैर्वेदैर्गीयते इति। यः असौ विष्णुः कृष्णः ब्रह्मशब्दवाच्यः सः सर्वैर्वेदैर्गीयते इति गोपालोपनिषदि तत्र एतदुक्तं वर्तते। अपि च सर्वे वेदा यत्पदम् आमनन्ति तपांसि सर्वाणि च यद्वदन्ति इति उत्तरत्र कठोपनिषद्यपि वर्तते। अतः कटवल्याञ्च एतदेव पठ्यते। एवञ्च अनेन अस्माकं किं ज्ञायते, सर्वाणि अपि वेदवाक्यानि भगवत्पराणि विष्णुबोधकानि भवन्ति इति अस्माकम् उपलब्धम्। इदानीं समन्वयाधिकरणम् आरच्यते। विषयो विषयश्चैव पूर्वपक्षस्ततोत्तरं प्रयोजनं च पञ्चैते आहुरधिकरणं बुधाः इति वर्तते। अतः इदानीं पुनः किं क्रियते, विषयो विषयश्चैव। अत्र विषयवाक्यं किं, विषयः इत्यस्य संशयः इत्यर्थः। अत्र संशयः कः इत्यादिकम् उच्यते। विषयवाक्यं कः इति अत्र उक्तं, सर्वे वेदा यत्पदम् आमनन्ति इत्यादि विषयवाक्यं भवति। संशयः कः, संशयः अत्र इति चेत् तत्र संशयः सर्ववेदवेद्यत्वं विष्णोः अयुक्तं न वा। सकलवेदवेद्यत्वं तत्र उच्यते इति उक्तं, तद्युक्तं वा न वा इति विचार्यते। यतः वेदेषु प्रायेण कर्मविधानदर्शनात् अयुक्तं तस्य तत्। एवञ्च वेदेषु प्रायेण अहरः सन्ध्याम् उपासीत, ज्योतिष्टोमेन स्वर्गकामो यजेत इति वर्तते। एवञ्च इदं वाक्यं किमुच्यते, अस्य वाक्यस्य तात्पर्यं किम् इति चेत्, स्वर्गेच्छुः पुरुषः ज्योतिष्टोमयागेन स्वर्गं भावयेत् इति शाब्दबोधः तत्र। एवञ्च स्वर्गे तत्र अधिकारी कः, यस्य स्वर्गविषये इच्छा वर्तते स एव अधिकारी भवति। एवञ्च स्वर्गेच्छुः सः ज्योतिष्टोमेन स्वर्गं भावयेत् इति शाब्दबोधः इति मीमांसायां लिख्यते। अर्थात्
ज्योतिष्टोम यागं विधाय तेन स्वर्गरूपं फलं प्राप्नुयात् इति तस्य वाक्यस्य बोधः इत्युच्यते। एवञ्च अस्मिन् वाक्ये विष्णोः प्रतिपादनं कुत्र श्रूयते? एतादृशानि वाक्यानि बहूनि उपलभ्यन्ते। पशुना यजेत पशुकामः, दद्ना सोमं दद्ना यजेत इत्यादीनि यागपराणि वाक्यानि बहूनि उपलभ्यन्ते। एवञ्च सर्वस्यापि वेदस्य भगवति तात्पर्यम् इति कथं वा वक्तुं युज्यते? कार्यपरत्वं कर्मपरत्वं यागादिरेव कर्मशब्दार्थः कः? धर्मः। एवञ्च यागादिरेव धर्मः। तादृशयागादिप्रतिपादकत्वम् अस्माकं दृष्टम्। अतः वेदेषु प्रायेण कर्मविधानदर्शनात् अयुक्तं तस्य तत् सकलवेदप्रतिपाद्यत्वं तस्य ब्रह्मणः सकलवेदप्रतिपाद्यत्वम् अयुक्तम् इति पूर्वपक्षः। कुतः इति चेत् तदुच्यते। वृष्टिपुत्र स्वर्गादि फलकानि कारीरि पुत्र काम्येष्टि ज्योतिष्टोमादीनि कर्माणि सांगानि सेति कर्तव्यानि विदधतः वेदाः दृश्यन्ते। वेदाः कथं वर्तन्ते इति अत्र निरूप्यते। इदानीं वेदेषु वृष्टिः वृष्टिकामः कारीर्या यजेत इति वाक्यम् उपलभ्यते। कारीरि इति कश्चन यागः। यः कारीरीयागं करोति तदानीं तस्मिन् प्रदेशे वृष्टिर्भवति इत्यर्थः। एवञ्च कारीर्या यजेत वृष्टिकामः इत्यत्र कारीरीयागेन वृष्टिं भावयेति बोधः भवति। तद्वदेव पुत्रकामः पुत्रेष्ट्या यजेत इति वर्तते। यः पुत्रमपेक्षते सः पुत्रेष्टि तादृश इष्टिं यागं कुर्यात् इति वर्तते। एवञ्च ज्योतिष्टोमेन स्वर्गकामो यजेत इति स्वर्गरूपफलं यः इच्छति सः ज्योतिष्टोमाख्य यागं सः कुर्यात् इति इत्यादीनि कर्मपराणि साङ्गानि सेति कर्तव्यानि विदधतः। तत्र अङ्गानि भवन्ति। अनुयाजयागः प्रयाजादि प्रयाजः अनुयाजः इत्यादि तद् प्रधानयागस्य अङ्गयागाः अपि भवन्ति। अनन्तरम् इति कर्तव्यता तत्र किम् इत्यपि उच्यते। एवञ्च इति कर्तव्यता सहितानां तत्र यागानां सर्वेषां पुनः कर्मपरत्वं तत्र वेदेषु अस्माकं दृश्यन्ते। इति कर्तव्यतानि विदधतः वेदाः दृश्यन्ते। ते च प्रमाणत्वेन स्वविषय अवगति पर्यवसायिनः विष्णुपरतया न शक्याः नेतुम् इति। ते च प्रमाणत्वेन स्वविषय अवगति पर्यवसायिनः तत्तद्विषय अवगति पर्यवसायिनः तानि वाक्यानि प्रमाणवाक्यानि वा न वा? प्रमाणवाक्यानि। सर्वोऽपि वेदः अस्माभिः प्रमाणम् इत्यङ्गीक्रियते। एवञ्च अपौरुषेयत्वाद् वेदस्य प्रामाण्यमपि उपलभ्यते। एवञ्च तानि वाक्यानि प्रमाणवाक्यानि वा न वा? प्रमाणवाक्यानि। एवञ्च प्रमाणत्वेन अङ्गीकृतं। परन्तु कुत्र तात्पर्यं वर्तते? ज्योतिष्टोमेन स्वर्गकामो यजेत, कारीर्या यजेत वृष्टिकामः, पुत्रेष्ट्या यजेत पुत्रकामः इत्यादि वाक्यानां तात्पर्यं कुत्र वर्तते? स्वविषय अवगति पर्यवसायिनः स्वस्वविषय ज्ञान जनन समर्थानि भवन्ति तानि वाक्यानि। न पुनः विष्णुपरत्वं। विष्णुं कृष्णं विष्णुं वा तानि वाक्यानि न बोधयन्ति। विष्णुपरतया न शक्याः नेतुं महता प्रयत्नेनापि तेषां वाक्यानां विष्णुपरत्वं वक्तुं नैव शक्य। पशुना यजेत पशुकामः इति वर्तते। अस्य वाक्यस्य विष्णुपरत्वं कथं भोः? यः पशुविषयक इच्छावान् पुरुषः
पशुना यदेत पशुकामः इति तावदेव वर्तते। अतः विष्णुपरत्वं तस्य वाक्यस्य कथं वक्तुं शक्यते? एवञ्च सर्वेषां वाक्यानां विष्णुपरत्वम् इति विषयवाक्यं यद्वर्तते तद् असमीचीनम् इति पूर्वपक्षः। अतः इति प्राप्ते तदानीम् उच्यते, किमुच्यते तदानीम्? ओम तत्त्वसमन्वयात् ओम इति उच्यते। तु किन्तु तत् तत् सर्ववेदवेद्यत्वं ब्रह्मणः अर्थात् विष्णोः सर्ववेदवेद्यत्वं यदस्माभिरुच्यते तत्तु तत् समन्वयात् अर्थात् अत्र उच्यते उपक्रमोपसंहारादि तात्पर्यनिर्णायक लिङ्गवत्वात् इत्यर्थः तस्य। इदानीं तदुच्यते। अवतरणिका भाष्यस्य टीकायां किमुक्तम् इदानीम्? अथ पूर्वार्थ इति पूर्वं हरेः वेदान्तवेद्यत्वम् अभिहितम्, इदानीं निखिलवेदवेद्यत्वम् अभिधीयते। वेदांत केवल उपनिषदैकगम्यत्वम् इति पूर्वम् अस्माभिरुक्तम्। एवञ्च उपनिषदैकगम्यत्वम् उक्तं किल। ओम तत्त्वसमन्वयात् इति सूत्रस्य कः अवसरः? कुतो वा इदं सूत्रं प्रवृत्तम् इति चेत् तत्र शास्त्रयोनित्वादि तत्र शास्त्रं योनिः ज्ञप्तिकारणं यस्य तत् शास्त्रयोनि तस्य भावः शास्त्रयोनित्वम् तस्मात् शास्त्रयोनित्वात् इति उक्तम्। अर्थात् शास्त्रमेव भगवद्विष्णोः बोधकारणं भवति इति तथा श्रुतम् इति तस्य वाक्य सूत्रस्य अर्थः अस्माभिः उपवर्णितः। तत्र पुनः एवञ्च उपनिषदां भवतु नाम सर्ववेदवेद्यत्वं कथं तत् किम शास्त्रयोनित्वादि सूत्रे तदुक्तं वा? एवञ्च अद्वैतिभिः यथा अङ्गीकृतं तथैव अस्माभिरपि अङ्गीक्रियते वा इति तत्र तैः किमुच्यते? तत्त्वावेदकवाक्यम् अतत्त्वावेदकवाक्यम् इति वाक्यद्वयं वेदेषु एव अङ्गीक्रियते तैः। तत्त्वावेदकवाक्यं वर्तते पञ्चवाक्यानि। सात्मा तत्त्वमसि श्वेतकेतो इदं सर्वं ब्रह्म, एतत् सर्वं यानि वाक्यानि उपलभ्यन्ते तानि पञ्चमहावाक्यानि यानि वर्तन्ते तानि तत्त्वावेदकवाक्यानि इत्युच्यन्ते। अन्येषां वाक्यानां तत्र अनुवादपरत्वं तैरङ्गीक्रियते। तथा भवद्भिरपि उपनिषदि अपि एवं क्रियते वा अथवा अन्यवेदवाक्यानां किं क्रियते? सकलवेदप्रतिपाद्यत्वम् अङ्गीक्रियते वा इति प्रश्ने सञ्जाते तदानीम् इदं सूत्रं प्रवृत्तं वर्तते। सकलवेदान्तवेद्यत्वम् इदानीम् उच्यते। तदेव उक्तं निखिलवेदवेद्यत्वम् अत्र अभिधीयते। अतः अस्य सूत्रस्य सार्थक्यं वर्तते। तेन प्राप्ते उक्तोऽर्थः दृढो भवति। तदेव उक्तं तत्र तेन प्राप्ते सति तत्र दृढो भवति। एवञ्च सर्वेषां वाक्यानां विष्णुपरत्वं यदा अस्माभिः प्रतिपाद्यते तर्हि सकलवेदवेद्यत्वं विष्णोः सिद्ध्यत्येव इति तदेव उच्यते। दृढो भवति। एवञ्च सकलवेदप्रतिपाद्यत्वमपि उपनिषत्प्रतिपाद्यत्वमपि दृढो भवति। तदानीं कुतः सर्ववेदप्रतिपाद्यत्वम् यदि अस्माभिः समर्थ्यते तर्हि उपनिषदां पुनः वेदभागः इति वेदस्य एको भागः इति यद्यङ्गीक्रियते तर्हि तत्प्रतिपाद्यत्वमपि वर्तते एव इति तस्मिन् विषये धार्ढ्यम् अस्माकं जायते इत्यर्थः। तत्र पूर्वोक्तैव आक्षेपसङ्गतिः। इदानीं सङ्गतिः का? आक्षेपकी सङ्गतिः इति वर्तते। सैव सङ्गतिः अत्रापि भगवतः वेद्यवेद्यत्वम् आक्षिप्य अत्र समाधानम् उच्यते अस्मिन् सूत्रे। अतः अत्र सङ्गतिः का सङ्गतिः इति चेत् आक्षेपकी सङ्गतिः इति ज्ञातव्यम्। फलं किम् इति चेत् प्राग्वत् निभाल्यम्
इति वर्तते वा? अतः अत्र किं वर्तते? आक्षेपकी संगतिः इति उक्तम्। कीदृशः आक्षेपः इति चेत् सकलवेदप्रतिपाद्यत्वं वर्तते वा न वा इति अत्र आक्षेपः कृतः। तस्य समाधानमिव अत्र उच्यते। एवञ्च फलं किम् इति चेत् पूर्ववदेव अत्रापि फलं तु प्राग्वत् निभाल्यम् इति वर्तते। किं भोः, किं वर्तते तत्र? फलं तु तत्र प्राग्वत् तत् निबाल्यं न कल्प्यम् इत्यर्थः। तस्य अर्थः निभाल्यम् इति वर्तते, कल्प्यम् इत्यर्थः तस्य। फलं तु प्राग्वत् कल्प्यम् इत्यर्थः। अनन्तरं पुनः तत्र किम् उक्तं? योऽसावसौ इति वर्तते। यः, तस्य अर्थः उच्यते। यः अर्थात् गोपालः, यत्पदम् इति यद्ब्रह्मस्वरूपम्, यः इत्यत्र गोपालः, योऽसावसौ इति वर्तते। उपनिषद्वाक्यं तत्र उक्तं, तस्य अर्थस्तु अत्र लिखितः तावदेव। गोपालः इति वर्तते। योऽसावसौ सर्वैः, यः असौ सर्वैर्वेदैर्गीयते इति वर्तते। गोपालोपनिषत्। अतः यः असौ इत्यस्य कः इति पुनः प्रश्नः जायते। किं शिवः वा गणपतिर्वा कः इति चेत् गोपालः इत्यर्थः इति स्फुटं निरूपितम् अस्ति। यः गोपालः इत्यर्थः, यत्पदम् इति यत् ब्रह्मस्वरूपम् इत्यर्थः, आमनन्ति इत्यस्य अभ्यस्यन्ति इत्यर्थः। ते वेदाः प्रमाणत्वं स्वविषयं कर्मैव बोधयेयुः न ईश्वरम्। एवञ्च ते वेदाः प्रमाणानि इति उच्यन्ते। वेदाः प्रमाणानि अथवा वेदाः प्रमाणं भवितुमर्हति। तत्र तदानीं प्रमाणत्वं कदा भवति वेदानाम् इति चेत् यदा कर्मपरत्वम् अङ्गीक्रियते तदैव प्रमाणत्वम्, ईश्वरपरत्वं न इति तेषां वादः। ये च केचन शब्दास्तत्र जीवेशपराः इव दृश्यन्ते ते विकलयज्ञाङ्गभूत कर्तृदेवतासमर्पणेन तत्रैव पर्यवस्यन्ति इति इत्यवोचाम एवं प्राप्ते। एवञ्च तर्हि सर्वाण्यपि वेदवाक्यानि कर्मपराणि इति मीमांसकानाम् अभिप्रायो वर्तते। परन्तु तत्रैव अग्निर्वै देवः इति भवति। तत्र कदाचित् देवताप्रतिपादकवाक्यमपि अस्माकं श्रूयते वेदेषु। एवञ्च तस्य कः अर्थः? इदानीं सर्वेषां वाक्यानाम् यदि कर्मपरत्वं भवद्भिरङ्गीक्रियते, कर्मतःपरतावादिनां कृते अयं प्रश्नः। विष्णु अथवा गणपतिः शिवः इति देवताप्रतिपादकत्वं कदाचित् श्रूयते किल तेषु वाक्येषु? तस्य को अर्थः इति प्रश्ने तदानीं तैरेव उच्यते न तत्र यज्ञस्य अङ्गभूतः भवति कर्ता, एवं यज्ञस्य अङ्गभूतः भवति देवः। अतः एवञ्च कर्तृप्रतिपादन यजमानः कः वर्तते इति यजमानस्य प्रतिपादकं वाक्यं भवति। अथवा तत्र यज्ञस्य द्वे रूपे द्रव्यं देवता च इति उच्यते। द्रव्यप्रतिपादकवाक्यं भवति, देवताप्रतिपादकत्वमपि कदाचित् तत्र वेदेषु उपलभ्यते। एवञ्च तेषां वाक्यानां तत्तद्देवानां स्वरूपकथने न तात्पर्यं, किन्तु यागाङ्ग देवताप्रतिपादकत्वेन तस्य एकवाक्यत्वं वर्तते। अतः
तत्र विष्णुप्रतिपादकत्वं वेदवाक्येषु श्रूयते इति न वक्तव्यम् इति इत्यवोचाम इति एवं प्राप्ते सति इदानीम् अत्र सिद्धान्तः उच्यते। ओम तत्त्वसमन्वयात् ओम सूत्र किन्तु तु इत्यस्य अर्थः किन्तु समस्तवेदवाक्य तु शब्दः शङ्काच्छेदार्थः तु इति वर्तते। या शङ्का भवद्भिः आशङ्किता तस्याः शङ्कायाः उच्छेदनार्थः वर्तते तु शब्दः। तु तन्न समीचीनम् इत्यर्थः। तत्तु सर्ववेदप्रतिपाद्यत्वं विष्णोः युक्तम् इति उच्यते। तत् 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 इत्यस्य अर्थः कः? तत् सर्ववेदप्रतिपाद्यत्वं विष्णोः यदस्माभिरुक्तं तत् विष्णोः युक्तम्। तत् युक्तम् कुतः इति चेत् समन्वयात्। समन्वयात् इत्यत्र अन्वयशब्दार्थः कः? अन्वयः नाम तात्पर्यलिङ्गम् इत्यर्थः। समन्वयत्वं समन्वयत्वं नाम किम् इति चेत् सुविचारितत्वम् इत्यर्थः। एवञ्च तात्पर्यलिङ्गानां तात्पर्यं कुत्र वर्तते? निर्णायकत्वं तत्र कस्मिन् इति सम्यक् सुविचारितत्वं वर्तते। अतः तत्तु अर्थात् ब्रह्मणः सकलवेदवेद्यत्वं समन्वयात् इत्यस्य उपक्रमोपसंहार अभ्यासोऽपूर्वता फलम् अर्थवादोपपत्ति च लिङ्गं तात्पर्यनिर्णये इति तात्पर्यनिर्णायकलिङ्गैः निश्चितं सुविचारितम् इत्यर्थः। सुविमृष्टैः तदेव उच्यते। सुविमृष्टैः उपक्रमोपसंहारादिभिः षड्भिः लिङ्गैः तत्रैव शास्त्रतात्पर्यात् तदेव उच्यते। उपक्रमोपसंहार अभ्यासापूर्वता फलम् अर्थवादोपचित लिङ्गं तात्पर्यनिर्णये इति उपसंहारादिभिः षड्भिः लिङ्गैः अर्थात् तात्पर्यनिर्णायकैः तत्रैव विष्णोः सकलवेदवेद्यत्वं वर्तते इत्यस्मिन् अर्थे एव शास्त्रतात्पर्यात् शास्त्रस्य तात्पर्यं तत्रैव वर्तते। अतः स एव तद्वेद्यः। अतः सः एव विष्णुरेव सकलवेदवेद्यः भवति इति अस्माकं सिद्धान्तः। तदेव सिद्धान्तसूत्रम् एव ओम तत्तु समन्वयात् इतरता कथं योऽसौ इत्यादि श्रुतिवाक्योपपत्तिः तदेव उच्यते। यदि एवं नाङ्गीक्रियते सकलवेदवेद्यत्वं यदि नाङ्गीक्रियते तर्हि अस्य वाक्यस्य का गतिः? तदानीं योऽसौ सर्वैः वेदैः गीयते इति स्फुटतया तत्र श्रूयते किल। सर्वैः वेदैः असौ गीयते। यः गोपालः असौ गोपालः विष्णुः सर्वैः वेदैः गीयते इति उक्तं किल। अत्र यदि केषाञ्चिद्वाक्यानां विष्णुपरत्वम् अङ्गीक्रियते केषाञ्चिद्वाक्यानां यज्ञपरत्वं यद्यङ्गीक्रियते अस्य वाक्यस्य अर्थः कः? का गतिः इति भवति। अतः तथा अपि च एतदपि सर्वे वेदा यत्पदम् आमनन्ति इति वर्तते। सर्वे वेदाः यत्पदं नाम पदं नाम पादम् इति नार्थः। यत्पदं नाम यत्स्वरूपम् आमनन्ति इति उक्तं। सम्यक् प्रतिपादयन्ति इत्यर्थः। अतः विष्णुस्वरूपमेव सर्वाण्यपि वाक्यानि वेदवाक्यानि प्रतिपादयन्ति इत्यस्य वाक्यस्य का गतिः यदि वेदैकदेशवेद्यत्वम् उच्यते इति अत्र प्रश्नः अत्र उक्तम्। इतरता कथं योऽसौ इत्यादि श्रुतिवाक्य उपपत्तिः श्रुतिवाक्यस्य समन्वयः कथं भवति? आहत एवं भगवान् पुण्डरीकाक्षः अपि च
केवलं वेदेषु एवम् उच्यते इति न स्मृतिग्रन्थेष्वपि सकलवेदप्रतिपाद्यत्वं श्रीकृष्णस्य विष्णोर्वर्तते इति स्वयमेव भगवान् श्रीकृष्णः एव गीतायां 15 अध्याये 15 श्लोके वेदैश्च सर्वैरहमेव वेद्यः वेदान्तकृत् वेदविदेव चाहम् इति तत्र स्फुटतया उक्तवान्। सर्वैरपि वेदैः अहमेव वेद्यः, अहमेव वेदान्तकृत् वेदवित् अहमेव। पूर्णरूपेण वेदानाम् अर्थः कः जानाति? भगवान् विष्णुरेव। वेदान्तकृत् कः? वेदान्तानां वेदानां रचनम् इति नार्थः, वेदानाम् उत्पत्तिः इति नार्थः, वेदानाम् आविर्भावः कस्मात्? भगवतः विष्णोरेव। अतः सृष्टिकाले एव तत्र यः अग्निमीळे पुरोहितम् इत्यादि यद् वेदवाक्यं वर्तते तत् अनादि तत्र मनसि स्थिताः। तत्र सृष्टिकाले तत्सर्वं भगवान् विष्णुरेव चतुर्मुखब्रह्माणम् उद्दिश्य उपदिदेश। तत्पूर्वं सर्वे तत्र वाक्यमपि तथैव वर्तते। निश्वासरूपेण अद्वैतभाष्ये एतदुच्यते। अत्र उच्यते वा न वा? अद्वैतभाष्ये एतदुच्यते। अस्य महतो भूतस्य निश्वसितमे तदृग्वेदः यजुर्वेदः सामवेदो अथर्ववेदः इति श्रुतिवाक्यं वर्तते। अस्य महतो भूतस्य निश्वसितमेतदृग्वेदः। महान् भूतः कः इति चेत् विष्णुरेव। एवञ्च तस्य निश्वासरूपेण मनसि स्थिताः एव वेदाः, आनुपूर्वीसहिताः मनसि स्थिताः वेदाः एव निश्वासरूपेण बहिरागताः। तदानीं भगवता नैव सृष्टाः। अपौरुषेयत्वम् अतएव वेदानां पुरुषनिर्मितत्वं केनापि निर्मितत्वं नाङ्गीक्रियते। अतः तत्र भगवान् पुण्डरीकाक्षः अतएव एवम् उक्तवान्। वेदैश्च सर्वैरहमेव वेद्यः अहमेव वेदान्तकृत्। वेदान्तकृत् इत्यस्य उपनिषदां सकलवेदानां कर्ता अर्थात् आविर्भावः, मत्तः आविर्भावः इति वदति। वेदविदेव चाहम्। पूर्णरूपेण वेदानाम् अभिप्रायं कः जानाति? ब्रह्मा जानाति। ततोप्यधिकरूपेण कः जानाति? लक्ष्मीः। ततोप्यधिकरूपेण साक्षात् भगवान् विष्णुः एव जानाति। अपि च भगवदनुग्रहेण लक्ष्मीः जानाति, अपि च ब्रह्मा जानाति। परन्तु स्वतन्त्ररूपेण भगवान् विष्णुदेव तत्सर्वं जानाति इति अस्य वाक्यस्य अर्थः। किं विदत्ते किमाचष्टे किमनूद्य विकल्पयेत् इत्यस्य हृदयं लोके नान्यो मद्वेद कश्चन मां विदत्ते अविदत्ते मां विकल्प्य अपोह्यते हि अहम् इति वा। श्रीमद् तत्र भागवते एतत् सर्वम् एकादशस्कन्धे भागवते उक्तम्। एतदुक्तं भवति इति अस्य अर्थः उच्यते। इदानीम् एतदुक्तं भवति। साक्षात् परम्पराभ्यां वेदाः ब्रह्मणि प्रवर्तन्ते। अस्य वाक्यस्य सर्वस्यापि इदानीम् अभिप्रायः कः इति उच्यते। साक्षात् परम्पराभ्यां वेदाः ब्रह्मणि प्रवर्तन्ते। वेदानां प्रवृत्ति कुत्र इति चेत् ब्रह्मबोधने एव वेदानां तात्पर्यं वर्तते इत्युच्यते। अतः ब्रह्मणि वर्तते। तत्र स्वरूपगुणनिरूपणेन ज्ञानकाण्डे साक्षात्, कर्मकाण्डे तु ज्ञानाङ्गभूतकर्मप्रतिपादनेन परम्परया इति मन्यन्ते। एवञ्च कर्मपरं वाक्यं सर्गकामो यजे तत्र पूर्वपक्षकाले किमुक्तं?
कारीर्या यजेत वृष्टिकामः स्वर्गकामो यजेत इति ज्योतिष्टोमेन स्वर्गकामो यजेत इत्यादीनि वाक्यानि वर्तन्ते तेषां वाक्यानां का गतिः तानि वाक्यानि विष्णुपराणि न भवन्ति केवलं कर्म बोधयन्ति किल इति पूर्वपक्षः कृतः तत्र इदानीं तस्यापि उत्तरं दीयते कर्मकाण्डे तु तत् कर्मकाण्डः इत्युच्यते विष्णुबोधकं यद् उपनिषद् वर्तते तस्य ज्ञानकाण्डः इत्युच्यते एवञ्च ज्ञानकाण्डे पुनः स्वरूपगुणनिरूपणेन ज्ञानकाण्डे साक्षात् तत्र विष्णुप्रतिपादकत्वं सकलवेदवेद्यत्वम् उक्तं तत्रापि उपनिषदां भगवत्प्रतिपादकत्वं कथम् इति चेत् तस्य स्वरूपमेव वाक्यानि उच्यन्ते सत्यं ज्ञानमनन्तं ब्रह्म इत्यादीनि वाक्यानि अपि च तद्गुणनिरूपणेन भगवती ये गुणाः सन्ति तेषां गुणानां निरूपणेन कानिचन वाक्यानि प्रवर्तन्ते एवञ्च स्वरूपगुणनिरूपणेन ज्ञानकाण्डे साक्षात् भगवत्परत्वम् उपनिषद्वाक्यानाम् अस्माभिः निश्चीयते कर्मकाण्डे तथा नास्ति कर्मकाण्डे पुनः ज्ञानाङ्गभूत ज्ञानस्य अङ्गभूतं किं कर्म यतः भगवदपरोक्षज्ञानं प्रति कर्म अङ्गं भवति एवञ्च अस्माभिः कर्म करणीयं भवति अहरः सन्ध्याम् उपासीत इत्यादिकमपि तत्र उच्यते यद्यत् कर्म उच्यते तत् आचार्यैः गीताभाष्येऽपि इदं स्फुटीकृतं वर्तते अतः यद्यत् कर्म अस्माभिः क्रियते तेषां कर्मणां कुत्र प्रयोजनं कर्मणैव हि संसिद्धिम् आस्तिदा जनकादयः इति वर्तते इत्यादिकं वर्तते परन्तु तत्र गोमत्याः कृष्णसन्निधौ इत्यादीनि वाक्यानि उपलभ्यन्ते तत्र किमुच्यते काशीमरणान्मुक्तिः इत्यपि वर्तते काशीं गत्वा तत्र यदि मरणं भवति तर्हि मुक्तिर्भवति इति वाक्यं श्रूयते एवम् एव अन्यान्यपि तत्र तत्र नदीस्नानेन उपवासकरणेन मुक्तिर्भवति इति वाक्यं श्रूयते तस्य का गतिः इति चेत् तदानीं गीताभाष्ये आचार्यैरुक्तं तानि वाक्यानि साक्षात् मुक्तिबोधकानि न भवन्ति तानि वाक्यानि ज्ञानजनकत्वेन तेषां कर्मणां ज्ञाने तात्पर्यं भवति कर्मणा किं भवति इति चेत् इदानीम् एकादशी व्रतं वर्तते अथवा तीर्थयात्रायाः अटनं भवति तस्य प्रयोजनं किम् इति चेत् तस्य प्रयोजनम् अन्तःकरणशुद्धिः शुद्धे अन्तःकरणे भगवतः ज्ञानं जायते भगवद्ज्ञानार्थम् अस्माभिः अस्माकं मनसि इच्छा जायते तदेव अन्तःकरणशुद्धिः इत्युच्यते एवञ्च अन्तःकरणशुद्ध्यर्थं कर्मणाम् आचरणं साक्षात् कर्म एव भगवत् साक्षात्कारं प्रति कारणं कदापि न भवति कर्मणा ज्ञानमातनोति इति वर्तते कर्मभिः ज्ञानसम्पादनं भवति अपरोक्षज्ञानमपि जायते कथम् इति चेत् अन्तःकरणशुद्धिद्वारा इत्युच्यते एवञ्च अन्तःकरणस्य शुद्धिर्भवति अन्तःकरणशुद्धिः नाम का इति चेत् अन्तःकरणशुद्धिर्नाम सहजरूपेण स्वाभाविकरूपेण यदा व्यक्तीनां मनसि भगवद्विषयकतत्त्वज्ञानसम्पादनार्थम् इच्छा जायते तदानीं तस्य अन्तःकरणं किञ्चित् शुद्धं वर्तते इत्यर्थः यदा तादृशी इच्छा यदा आधिक्यम् उपलभ्यते अर्थात् अधिकरूपेण तादृश इच्छैव अस्माकं मनसि इच्छा जायते सैव इच्छा यदि मनः व्याप्रियते तदानीं पुनः
पूर्णरूपेण अस्माकम् अन्तःकरणं शुद्धम् इति ज्ञातव्यम् इत्युच्यते। तदर्थं तादृश अन्तःकरणशुद्ध्यर्थं कर्मणाम् उपयोगः। अतः एकादशीव्रतस्य आचरणेन, दानेन, यज्ञेन अथवा तीर्थयात्रा अटनेन च किं प्रयोजनं? साक्षात् भगवतः अपरोक्षज्ञानं न भवति, भगवतः साक्षात्कारः नैव सिद्ध्यति, किन्तु अन्तःकरणशुद्धिर्भवति। शुद्धे अन्तःकरणे ज्ञानं सम्पादयितुम् इच्छा जायते, एवञ्च अनया इच्छया ज्ञानसम्पादने प्रवृत्तिर्भवति। ज्ञानेनैव परं पदम्। अनन्तरं तमेवं विदित्वा अतिमृत्युमेति नान्यः पन्था विद्यते अयनाय। अयनाय मोक्षाय अन्यः पन्थाः, अन्यः कश्चन मार्गः न विद्यते। तमेवं विदित्वा तस्य ज्ञानं सम्पाद्य, तत्त्वज्ञानं सम्पाद्य एव उपासना करणीया भवति। तत्त्वज्ञानं सम्पाद्य एव भक्त्या भगवदपरोक्षज्ञानं जायते इति सिद्धान्तः। अतः तदुच्यते। एवञ्च ज्ञानकाण्डे साक्षात् भगवत्परत्वं वाक्यानां, कर्मकाण्डे पुनः ज्ञानाङ्गभूतकर्मप्रतिपादनेन ज्ञानस्य अङ्गभूतं भवति कर्म। एवञ्च तादृशकर्मप्रतिपादनेन एतादृशं कर्म करणीयम् इत्युच्यते। तेन कर्मणा किं भवति? अन्तःकरणशुद्धिर्भवति। अनन्तरं किं भवति? ज्ञानं जायते इति। ज्ञानाङ्गभूतकर्मप्रतिपादनेन परम्परया मन्यन्ते, परम्परया भगवत्परत्वम् अङ्गीकर्तुं शक्यते इति। तदेव उच्यते। तत्तु औपनिषदं पुरुषं पृच्छामि इति वर्तते। तत्र औपनिषदं पुरुषं पृच्छामि इति बृहदारण्यके उक्तम्। अर्थात् किं? तमेतं वेदानुवचनेन ब्रह्मणा विविदिशन्ति इति बृहदारण्यके एव एतदपि वाक्यं श्रूयते। अत्र किम् उच्यते? तन्तु औपनिषदं पुरुषं पृच्छामि इति वर्तते। औपनिषदं पुरुषम् अर्थात् उपनिषद्वेद्यः यः विष्णुः वर्तते, तादृशं पुरुषम् एव अहं पृच्छामि इति उपनिषद्वेद्यत्वं तत्र स्फुटतया उपनिषदि एव प्रतिपादितम्। अपि च तमेतं वेदानुवचनेन ब्राह्मणाः विविदिशन्ते। ब्राह्मणाः वेदितुम् इच्छन्ते। कथम् इति चेत् वेदानुवचनेन, वेदव्याख्यानेन, वेदभाष्यस्य अध्ययनेन ते ब्राह्मणाः विविदिशन्ति, ज्ञातुमिच्छन्ति, ब्रह्माणं ज्ञातुमिच्छन्ति इति उक्तम्। एवञ्च वेदव्याख्यानेन, वेदस्य ज्ञानेनैव, अर्थात् वेदवेद्यत्वं भगवतः अत्र उक्तं वर्तते। एवञ्च सकलवेदवेद्यत्वम् अस्माकं सिद्ध्यति इत्यत्र एतत् सर्वम् अत्र उपलभ्यते। पुनः उत्तरत्र अत्रैव इदानीं भाष्ये एव पूर्वं या आशंका अत्र प्रकटिता वर्तते, तस्याः आशंकायाः, पूर्वपक्षीय आशंकायाः अपि उत्तरम् उत्तरत्र अत्र उच्यते। हरये नमः।